శ్రీమతే రామానుజాయ నమః శ్రీమద్వరవర మునయే నమః మణవాళ మామునిగళ్ అరుళి చేద శ్రీ దేవరాజ మంగళం యశ్చక్రే దేవరాజస్య మంగళాశాసనం ముదా తం వందే రమ్య జామాతృ మునిం విశదవాగ్వరం मंगलं वेधसो वेदी मेदिनी गृह मेधिने वरदाय दया धाम्ने धीरोदाराय मंगलं मंगलं वेधसो वेदी मेदिनी गृह मेधिने वरदाय दया धाम्ने धीरोदाराय मंगलं वाजि मे देवपाहो मे धातुरुत्तर वेदितः उदिताय हुतादग्नेः उदाराङ्गाय मङ्गलम् यजमानं विधिं वीक्ष्य स्मयमानमुखश्रिये दयामानदृशे तस्मै देवराजाय मङ्गलम् वारिदश्यामवपुषे विराजत्पीतवाससे वारणाचलवासाय वारिजाक्षाय मङ्गलम् अद्यापि सर्वभूतानामभीष्टफलदायिने प्रणतार्तिहरायास्तु प्रभवे मम मङ्गलम् दिव्यावयवसौन्दर्य दिव्याभरणहेतये दन्तावलगिरीशाय देवराजाय मङ्गलम् पुरुषाय पुराणाय पुण्यकोटिनिवासिने पुष्पितोदारकल्पद्रुकमनीयाय मङ्गलम् काञ्चनाचलशृङ्गाग्रकालमेघानुसारिणे सुपर्णां सावतं साय सुरराजाय मङ्गलम् भोगापवर्गयोरेकं वाञ्छद्भ्यो ददते द्वयं श्रीमद्वरदराजाय महोदाराय मङ्गलम् मतङ्गजाद्रितुङ्गाग्रशृङ्गशृङ्गारवर्ष्मणे महाकृपाय मद्रक्षादीक्षितायास्तु मङ्गलम् श्रीकाञ्चीपूर्णमिश्रेण प्रीत्या सर्वाभिभाषिणे अतीतार्चाव्यवस्थाय हस्त्यद्रीशाय मङ्गलम् अस्तु श्रीस्तनकस्तूरी वासनावासितोरसे श्रीहस्तिगिरिनाथाय देवराजाय मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् आळ्वारेम्बेरुमानार् जीयर् तिरुवडिगळे शरणम्।